श्री अष्टलक्ष्मीस्तोत्र प्रारम्भयामि हि श्री आदिलक्ष्मि सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममयि मुनिगणवन्दितमोक्षप्रदायिनि वेदनुते पङ्कजवासिनि देवसुपू पूजितसद्गुणवर्षिणि शान्तयुते जय जय हे मदसूदनकामिनि आदिलक्ष्मि सद पालय मां श्रीधानलक्ष्मि अयि कलिकल्मिषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मदसूदनकामिनि धान्यलक्ष्मि सदपालय मा धैर्यलक्ष्मि जयवरवर्णिनि वैष्णविभार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगुणपूजितशीघ्रफलप्रदज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचिनि साधुजनाश्रितपादयुते जय जय हेमदसूदनकामिनि धैर्यलक्ष्मि सदपालय श्री गजलक्ष्मी जय जय दुर्गिति नाशिनी कामिनि सर्वफलप्रदशास्त्रमये रथगचतुर्गपदान्तसमामृत परिजनमण्डितलोकनुते हरिहर ब्रह्म सुपूजितसेवित तापनिवारणि पादयुते जय जय हे मदसूदनकामिनि गजलक्ष्मीरूपेण पालय माम् श्रीसन्तानलक्ष्मि अयि गगवाहिनि मोहिनिचक्रिणि राघविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितेशिणि सुरशब्दभूषितगाननुते सकलसुरासुर देवमुनीश्वर पादयुते। जय जय हेमदसूदनकामिनि सन्तानलक्ष्मि सदपालय मा श्रीविजयलक्ष्मि जयकमलासिनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्जित कुङ्कुमसुरभूषितवासितवाग्दनुते कनकधरास्तुतवैभवन्दितशङ्करदेशिखमान्यपदे जय जय हेमदसूदनकामिनि विजयलक्ष्मी सदपालय मां श्रीविद्यालक्ष्मी प्रणतसुरेश्वरि भारती भार्गवि मणिमयभूषित मणिमयभूषितकर्णविभूषणि शान्तिसमामृतहास्य मुखे नवनिदेदायिनी कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हेमद सुदनकामिनि विद्यालक्ष्मी सदा पालय मा श्रीधनलक्ष्मि धिमि धीमिधिं धीमि धिं धिमि धिं धिमि धुन्दुविनादसम्पूर्णमये घम गम घम घं घम घं घम घं घम शङ्कनिवादसुवाद्यनुते वेदपुराण इतिहासुपूजित वैदिकमार्गप्रदर्शयुते जय जय हे मदसूदनकामिनि धनलक्ष्मीरूपेण पालय ಯ ಇತಿ ಶ್ರೀ ಅಷ್ಟಲಕ್ಷ್ಮಿ ಸ್ತೋತ್ರ ಸಂಪೂರ್ಣ ನಾನು ಯಾವ ಥರ ಹಾಡಿದ್ದೀನಿ ಹೆಂಗೆ ಹಾಡಿದ್ದೀನಿ ಯಾವ ಥರ ಅನ್ನಿಸ್ತು ಅಂತ ನನಗೆ ಕಮೆಂಟ್ ಮುಖಾಂತರ ತಿಳಿಸಿ ಇದು ವರಲಕ್ಷ್ಮಿ ಹಬ್ಬದ ದಿನ ದರ ಶುಕ್ರವಾರ ಈ ಅಷ್ಟಲಕ್ಷ್ಮಿ ಸ್ತೋತ್ರ ಅನ್ನೋದರಿಂದ ಮನಸ್ಸಿಗೆ ನೆಮ್ಮದಿ ಶಾಂತಿ ಆಮೇಲೆ ದುಡ್ಡಿನ ಕೊರತೆ ಇದ್ದರೆ ಎಲ್ಲ ಅನುಕೂಲವಾಗುತ್ತೆ ಥ್ಯಾಂಕ್ ಯು ಥ್ಯಾಂಕ್ ಯು ಫಾರ್ ದ ವಾಚಿಂಗ್ ಮೈ ವಿಡಿಯೋ ಫ್ರೆಂಡ್ಸ್ ಬಾಯ್ ಬಾಯ್